कृष्णार्जुन महोदय प्रथमश्लोकं वदतु। म्यूट् मध्ये अस्ति। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। मल्लिकार्जुन महोदय। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। तर्जनी भगिनी। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिंस्तथा संरक्ष्य ननु कुर्याम विश्वं शान्तिसमन्वितम्। विश्वं शान्ति समन्वितं। शान्ति न शान्ति समन्वितम् इति एकमेव पदं। सम्यक्। विश्वशान्तिसमन्वितम्। विश्वं शान्ति समन्वितम्। विश्वं शान्तिसमन्वितम्। अनन्तरं तत्र संस्कृतिं तथा इति तत्र पदद्वयं तत्र मध्ये सन्धिः न भवति। अस्तु तर्हि गतसप्ताहे वयं तत्र बन्धुवाचकशब्दानां विषये पठितवन्तः इति स्मरामि। अनन्तरं रुचिवाचकशब्दानां विषये अपि पठितवन्तः। आम् स्मरन्ति? हा, तत्र ये अभ्यासाः सन्ति तान् अभ्यासान् भवन्तः पठितवन्तः? आम् किञ्चित् किञ्चित् इति वदति महोदय। अस्तु तर्हि वयं अग्रे सरामः। तत्र अग्रिम उदाहरणं मम दूरवाणी अस्ति। एषा दूरवाणी सैमसंग दूरवाणी। ईदृशी दूरवाणी भवतः अस्ति वा कृष्णार्जुन महोदय? सैमसंग ईदृशी तत्र दूरवाणी ईदृशी इति। मम समीपे नास्ति महोदय। अस्तु सादृशी तादृशी दूरवाणी मम समीपे नास्ति। कीदृशी दूरवाणी अस्ति? मम समीपे आईफोन दूरवाणी अस्ति। आईफोन सदृश दूरवाणी अस्ति। सम्यक्। सो तत्र ईदृशी ईदृशः ईदृशम् इति तत्र विशेषणत्वेन भवति। उदाहरणं तत्र वयं तत्र 1.3 गच्छामः। सेक्शन 1.3 पेज नंबर 6 तत्र एवं कुर्मः। पुस्तकमध्ये दर्पणः कोष्टकं मध्ये 1.6 कुत्र अस्ति? पेज नंबर 6 सेक्शन 1.3 अभ्यास पुस्तके। अभ्यास पुस्तकं। सो तत्र दर्पणः अस्ति। सो एवं एकः पृच्छति उदाहरणं कृष्णार्जुन कीदृशः दर्पणः कीदृशः दर्पणः इति प्रश्नः। उत्तरम् ईदृशः दर्पणः इति। तत्र ईदृशः दर्पणः। अस्तु वा? वयं किं कुर्मः? वयं तत्र एवं रो वैस् गच्छामः तत्र। अस्तु वा? तर्जनी भगिनी कीदृशः मञ्चः? म्यूट् मध्ये अस्ति भवती। ईदृशमञ्चः। ईदृशः मञ्चः। अस्तु तर्जनी भगिनी भवती पृच्छतु कीदृशः विद्युद्दीपः? मल्लिकार्जुन महोदय उत्तरं वदति। कीदृशविद्युद्दीपः? कीदृशः विद्युद्दीपः? कीदृशः विद्युद्दीपः? क्षम्यतां महोदय, अहं न शृणोमि। कीदृशः विद्युद्दीपः? सः न शृणोति इति वदति। राधा भगिनी पृच्छतु। भगिनी कीदृशः विद्युद्दीपः?
भगिनी अभ्यासपुस्तके पेज् 6 ईदृशः विद्युद्दीपः। ईदृशः विद्युद्दीपः। अस्तु, अनन्तरं राधा भगिनी कृष्णार्जुन कीदृशः करदीपः पृच्छतु तथा। महोदय कीदृशः करदीपः? ईदृशः करदीपः। इदानीं तु अहं किमपि न वदामि, भवन्तः एव पृच्छन्ति, भवन्तः एव उत्तरं वदन्ति। कृष्णार्जुन तर्जनी मण्डप। कीदृशः मण्डपः? ईदृशः मण्डपः। तर्जनी राधा पादत्राणं। कीदृशः पादत्राणं? न न न न कीदृशं? कीदृशं पादत्राणं? सा वदतु वयं न वदामः। कीदृशं कङ्कणं? एकक्षणं मल्लिकार्जुनी होल्ड ऑन मल्लिकार्जुन जी भवतः ऑडियो सम्यक् अस्ति वा इदानीं? सम्यक् अस्ति। अस्तु सम्यक्। सो तर्जनी भगिनी मल्लिकार्जुनं पृच्छतु। कीदृशं पादत्राणं? ईदृशं पादत्राणं। मल्लिकार्जुन राधा कङ्कतं। राधा भगिनी कीदृशं कङ्कतं? ईदृशं कङ्कतं। राधा कृष्णार्जुन। महोदय कीदृशं भावचित्रं? ईदृशं भावचित्रं। कृष्णार्जुन तर्जनी। कीदृशं सीवनयन्त्रं? कीदृशं सीवनयन्त्रं? तर्जनी मल्लिकार्जुन। किं पृच्छामि? अस्ति किल अत्र पश्यतु। ओके तत्र अभ्यासपुस्तके सेक्शन 1.3। क्षम्यतां महोदय, टुक् अनदर् बुक्। पुस्तकं नास्ति। अस्तु राधा भगिनी भवती पृच्छतु। कीदृशं वातायनं महोदय? ईदृशं वातायनं? मल्लिकार्जुन कृष्णार्जुन। कीदृशा जवनिका? कीदृशी जवनिका। कीदृशी जवनिका? ईदृशी जवनिका। सम्यक्। कृष्णार्जुन अनन्तरं तर्जनी। कीदृशी यानपेटिका? ईदृशी यानपेटिका। भवती प्राप्तवती वा पुस्तकं? तर्जनी मल्लिकार्जुन। कीदृशी मापिका? कीदृशी कीदृशी मापिका? ईदृशी मापिका। मापिका। अस्तु, भवती तथा गतवती। कीदृशी पाञ्चालिका राधा भगिनी? ईदृशी पाञ्चालिका। अस्तु, राधा कृष्णार्जुन। कीदृशी द्विचक्रिका? ईदृशी द्विचक्रिका। कृष्णार्जुन तर्जनी। कीदृशी माला? निधानिका। कीदृशी निधानिका? ईदृशी निधानिका। तर्जनी मल्लिकार्जुन। कीदृशी माला? ईदृशी माला। कीदृशी पुष्पधानी राधा भगिनी? ईदृशी पुष्पाधानी। राधा कृष्णार्जुन। कीदृशी दूरवाणी? ईदृशी दूरवाणी। कृष्णार्जुन तर्जनी। कीदृशी कर्तरी? ईदृशी कर्तरी। इदानीं किमपि एकं पदं एकः एकं पदं वदति, अन्यः तत्र कीदृशी तत्र कीदृश तद् अनुगुणं लिङ्गानुगुणं योजयति, प्रश्नं पृच्छति। तृतीयः तत्र वाक्यं वदति। यदा वाक्यं वदति तत्र तादृश इति वदामः, ईदृश इति न, तादृश इति वदामः। अस्तु वा? तर्हि तर्जनी भगिनी एकं वस्तु वदतु, किमपि वस्तु।
किमपि वस्तु मनसि यदागच्छति तद् सङ्गणकम् सङ्गणकं तत्र मल्लिकार्जुन प्रश्नः कीदृशं सङ्गणकम् राधा भगिनी उत्तरं म्यूट् मध्ये अस्ति म्यूट् मध्ये अस्ति राधा भगिनी ईदृशं सङ्गणकं किम् उक्तवान् तादृश इति तादृशं सङ्गणकं सङ्गणकम् इदानीं भवती एकं पदं वदतु किमपि पदं कीदृशी न, उत्पीठिका एकं पदं वदतु पदम्। उत्पीठिका उत्पीठिका कृष्णार्जुन प्रश्नः कीदृशी उत्पेटिका तर्जनी उत्तरं तादृशी उत्पीठिका तादृशी उत्पीठिका तर्जनी भगिनी एकं पदं पुष्पं पुष्पं मल्लिकार्जुन प्रश्नः कीदृशं पुष्पं राधा भगिनी उत्तरं प्रश्न वा उत्तरं वा महोदय उत्तरं मल्लिकार्जुन प्रश्नः कः कीदृशं पुष्पं पुष्पं भगिनी तादृशं पुष्पम् अस्तु कृष्णार्जुन पदं दूरवाणी दूरवाणी तर्जनी प्रश्नः कीदृशी दूरवाणी मल्लिकार्जुन उत्तरं तादृशी दूरवाणी राधा भगिनी पदं लेखिनी लेखनी कृष्णार्जुन प्रश्नः कीदृशी लेखनी तर्जनी उत्तरं तादृशी लेखनी उपनेत्रं कीदृशम् उपनेत्रं तादृशम् उपनेत्रम् अस्तु सम्यक् तत्र ईदृश तादृश तथा भवति तत्र वयं अत्र तु तत्र तादृश इति वयं एवं तत्र किं वदामः किं वदामः तत्र प्रिफिक्स् रूपेण समस्तपदत्वेन अपि तस्य प्रयोगः भवितुमर्हति यथा पाञ्चालिका ईदृशपाञ्चालिका इति एकमेव पदम् अस्तु वा अथवा तादृशपाञ्चालिका कीदृशपाञ्चालिका इति तत्र सामान्यतया प्रश्नः भवति चेत् प्रश्नः तु शङ्का अस्ति एका शङ्का सो कीदृशी पाञ्चालिका कीदृशी पाञ्चालिका सो द्वे पदद्वयं वा एकमेव वा प्रश्नः भवति पदद्वयम् उत्तरं भवति एकं पदं वा पदद्वयं वा तत्र चिन्ता नास्ति सो कीदृशी पाञ्चालिका तादृशी पाञ्चालिका अथवा तादृशपाञ्चालिका तादृशपाञ्चालिका सो उत्तरे एकमेव पदं भवतु पदद्वयं भवतु चिन्ता नास्ति यदा प्रश्नः भवति तदा तु पदद्वयम् अस्तु महोदय सम्यक् तर्हि अनन्तरं तत्र उदाहरणं कृष्णार्जुनमहोदयः अस्ति गोविन्दः अस्ति कृष्णार्जुनस्य अपेक्षया तत्र गोविन्दः वामनः सः उन्नतः अहं वामनः उन्नतः वामनः अमेरिकादेशः अस्ति भारतदेशः अस्ति भारतदेशस्य अपेक्षया अमेरिकादेशः विशालः इति अधिकः विशालः अस्ति तत्र अनन्तरं नूतनं अथवा पूर्वतनम् इति पूर्वतनम् अथवा पुरातनं नाम पुरा इति भवति पूर्वतनं नाम पूर्वं यदासीत् इति भवति सो तत्र पुरातनं नूतनम् उदाहरणं
तत्र रामायणं पुरातनं, रामायणं पुरातनं भवति। तत्र अन्यत् किमपि नूतनं काव्यं रामायणस्य महाभारत रामायणस्य अपेक्षया महाभारत तत्र कालिदासस्य रघुवंशं नूतनं, तत्र तद् पुरातनम्, एतद् एकरीत्या नूतनं भवति तथा। तथैव बृहत् अन् लघु इति, तत्र तु बृहत् इति वदामः, तत्र बृहत् भवनं अथवा लघु भवनं तथा वदामः। बृहत् कार्यं गृहकार्यं बृहत् कार्यं बृहत् कार्यं भवितुम् अर्हति, तत्र बृहत् इति वदामः तत्र। तथैव दीर्घ ह्रस्व इति, उदाहरणं तत्र दीर्घः ह्रस्वः इति, उदाहरणं दण्डः, दण्डः इति वदामः, दण्डः दीर्घः भवति अथवा दण्डः ह्रस्वः भवति। दीर्घः ह्रस्वः, ह्रस्वः इत्युक्ते लघु, लघुः इति अर्थः तत्र। दीर्घः इत्युक्ते एवं, तत्र दैर्घ्यम् इति वदामः किल, दैर्घ्यविषये दीर्घः ह्रस्वः। अथवा स्थूलः, कश्चित् जनः स्थूलः भवति, अपरः तावान् स्थूलः न भवति। उदाहरणं तत्र बैडन्, सः बैडन् महोदयः कृशः, ट्रम्प् महोदयः स्थूलः, स्थूलः कृशः। अनन्तरम् अधिकं किञ्चित्, उदाहरणम् अधिकम् इत्युक्ते सः अधिकं खादति, बालकः अधिकं खादति, वृद्धः किञ्चितेव खादति, किञ्चित् खादति, अधिकं किञ्चित् इति। स्वल्पमपि सम्यक् एव, स्वल्पमपि सम्यक् एव, स्वल्पम् अल्पम् अपि सम्यक् एव। तो एवम् अत्र न्यूनम् इति न्यूनं न्यूनं नाम तद् किञ्चित् भिन्नं तत्र। तत्र न्यूनमपि वक्तुं शक्नुमः, किञ्चित् न्यूनीकरोतु तत्र, इत्युक्ते अधिकं मास्तु, यत् दत्तवती ततः किञ्चित् अपसारयतु इति, न्यूनीकरोतु। उदाहरणं कदाचित् गृहे माता अथवा भगिनी वा तत्र किम् इड्ली खाद्यं 4 इड्ली खाद्यानि ददाति, तदा पुत्रः वदति चतुष्टयं न अपेक्षितं, न्यूनीकरोतु, 2 ददातु इति वदति तथा। तथैव अपेक्षया इति एकं पदम्, अहं पूर्वमेव तस्य प्रयोगमपि कृतवान्, अपेक्षया इति। तत्र कृष्णार्जुनमहोदयः अस्ति, कृष्णार्जुनमहोदयस्य अपेक्षया गोविन्दः वामनः, गोविन्दस्य अपेक्षया कृष्णार्जुनः उन्नतः। यदा अपेक्षया इति भवति तत्र षष्ठी विभक्त्यन्तं पदं भवति, कृष्णार्जुनस्य अपेक्षया अथवा गोविन्दस्य अपेक्षया इति। उदाहरणं पाकिस्तानस्य अपेक्षया भारतदेशे तत्र अनेके क्रिश्चियन् जनाः सन्ति, क्रैस्तमतीयाः सन्ति, पाकिस्तानस्य अपेक्षया अनेके सन्ति। अथवा पाकिस्तानस्य अपेक्षया इण्डोनेशिया देशे अधिकाः मुस्लिं जनाः सन्ति, तथा देशः देशस्य अपेक्षया इति एवं कुर्मः। तत्र विरुद्धार्थक अथवा तत्र विशेषणत्वेन सन्ति किल, स्थूलः, नूतनः, दीर्घः, ह्रस्वः इत्यादिकं, तद् स्वीकृत्य अपेक्षया इति पदमपि स्वीकृत्य एकैकं वाक्यं वदामः। यथा उदाहरणं तत्र iPhone
10 इति या दूरवाणी अस्ति तदपेक्षया साम्संग S22 नूतना अस्ति। दूरवाणी उपकरणं नूतना अस्ति। नूतना दूरवाणी दूरवाणी उपकरणम् इति वदामः तदा तु नूतनम् इति भवति। उपकरणं नूतनं। दूरवाणी इति वदामः तदा तु दूरवाणी नूतना इति भवति। अस्तु वा? एकैकवाक्यं वदामः। अस्तु वा? कृष्णार्जुनमहोदय, अपेक्षया इति पदम् अनन्तरम् अपेक्षा इति पदं भवतु तत्र अन्यत् तत्र विशेषणपदमपि एकं भवतु। तत्र पदद्वयमपि योजयित्वा एकं वाक्यं वदतु। किं वदामि? अस्तु, तत्र उदाहरणं वदामि। भवान् कुत्र वसति? किं नगरं भवतः? अहं प्रिन्स्टन् जंक्शन् नगरे वसामि। हा, कुत्र? प्रिन्स्टन् जंक्शन् इत्युक्ते न्यूजर्सी वा? न्यूजर्सी। सो इदानीं तु न्यूजर्सी राज्यं कालिफोर्निया राज्यम्। अस्तु वा? तत्र जनसंख्या अधिका अथवा न्यूना? तथा वदतु। न्यूजर्सी। वदतु वदतु। अपेक्षया न्यूजर्सी कैलिफोर्निया राज्ये अपेक्षया राज्यस्य किल षष्ठी इति राज्यस्य कैलिफोर्निया राज्यस्य अपेक्षया न्यूजर्सी राज्ये जनसंख्या न्यूना अस्ति। सम्यक्, उत्तमं। राधा भगिनी, अपेक्षया इति भवतु, अनन्तरं किमपि विशेषणं तत्र योजयतु, तथा एकं वाक्यं रचयतु। अनम्यूट् करोतु प्रथमम्। रावणस्य अपेक्षया आञ्जनेयस्य बुद्धिबलम् अधिकम्। बुद्धिबलम् अधिकम्। अस्तु, तर्जनी भगिनी। पिज़्ज़ायाः अपेक्षया रोटिका अधिकं स्वास्थ्यवर्धक अस्ति। सो पिज़्ज़ा खाद्यस्य, पिज़्ज़ा इति आङ्ग्लपदं, तत्र खाद्यमिति योजयामः। पिज़्ज़ा खाद्यस्य अपेक्षया रोटिका तत्र किम् उक्तवती? आरोग्यकरी। अस्तु, मल्लिकार्जुन महोदय। शिकागो नगरस्य अपेक्षया डालस् नगरे तेजः सूर्यरश्मि अधिकम् अस्ति। सूर्यतापः अधिकः भवति। अस्तु, सम्यक्। पुनः एकवारं कुर्मः। कृष्णार्जुन महोदय, अपेक्षया। भारतदेशस्य अपेक्षया अमेरिका देशस्य वैशाल्यम् अधिकम्। सम्यक्। राधा भगिनी। म्यूट् मध्ये अस्ति भगिनी। धनं करोमि। तर्जनी भगिन्याः केशस्य अपेक्षया मम केशम् अधिकम्। मम केशाः अधिकाः सन्ति। मम केशाः अधिकाः। अस्तु। किमर्थम्? सा तु एवं कृतवती अस्ति, तदर्थमेव। कृष्णार्जुन महोदय केशस्य सर्वाधिकम् अस्ति। तत्र
तर्जनी भगिनी अपेक्षया मम अपेक्षया गोविन्दमहोदय अधिकं संस्कृतं जानाति। अस्तु सर्वेभ्यः मल्लिकार्जुन महोदय तद् सत्यं वा इति न जानीमः परन्तु उत्तमं वाक्यं तु शुद्धमस्ति। मल्लिकार्जुन महोदय बलिचक्रवर्तस्य अपेक्षया उपेन्द्रः वामनः अस्ति। बलिचक्रवर्ती तत्र चक्रवर्तिनः इति भवति अस्तु वा नकारान्त पुल्लिङ्गशब्दः तदर्थमेव चक्रवर्तिनः इति भवति। षष्ठीरूपं किं भवति महोदय? चक्रवर्तिनः एव षष्ठीरूपं वा? सत्यं चक्रवर्तिनः सत्यं तत्र बहुवचनमपि तथैव चक्रवर्ती चक्रवर्तिनौ चक्रवर्तिनः इति प्रथमा विभक्ति द्वितीया विभक्ति बहुवचनं पंचमी षष्ठी एकवचनं च रूपाणि समानानि चक्रवर्तिनः इति। केवलं बलि पदम् उपयुज्य किम् अस्ति? बलेः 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 बलिः बलेः बलेः अपेक्षया उपेन्द्रः वामनः अस्ति। अस्तु बलि महाराज राजा महाराज अकारान्त शब्दमेव चक्रवर्ती सत्यं पर सः तु बलि इति वक्तुम् इच्छति मल्लिकार्जुन केवलं बलि बलेः। अस्तु तर्हि वयम् अग्रे सरामः। तत्र अपेक्षया इति अभवत्। तथैव कुत्र इति प्रश्नं जानीमः वयं कुत्र अस्ति अत्र अस्ति तत्र अस्ति अन्यत्र अस्ति सर्वत्र अस्ति इति प्रश्नाः अथवा उत्तरं भवति। अथवा गृहे अस्ति मन्दिरे अस्ति कार्यालये अस्ति अथवा शालायाम् अस्ति अथवा नगर्याम् अस्ति तथा वदामः। उदाहरणं जगन्नाथः पुरी पुर्याम् अस्ति इति वदामः। तत्र कुत्र इति प्रश्नः। अनन्तरम् अहम् उक्तवान् अत्र तत्र अन्यत्र सर्वत्र इति। तथैव यत्र तत्र यथा पूर्वम् आसीत् यथा तथा यावत् तावत् तथा यत्र तत्र इति तत्र पदद्वयं योजयित्वा वयं तत्र भवति। उदाहरणं यत्र शर्करा भवति तत्र पिपीलिकाः आगच्छन्ति। यत्र शर्करा भवति शर्करा भवति अथवा गुडः भवति तत्र पिपीलिकाः आगच्छन्ति पिपीलिकाः आगच्छन्ति। यत्र तत्र इति प्रश्नः। यत्र संस्कृतवर्गः भवति तत्र सन्तोषः अस्ति। तत्र गोविन्दमहोदयस्य भवति। तत्र सन्तोषः भवति। यत्र तत्र यत्र योगेश्वरः कृष्णः यत्र पार्थः भवति तत्र श्रीः विजयः इत्यादिकं भवति इति संजयः वदति भगवद्गीतायां। यत्र तत्र इति तत्र पदद्वयं योजयित्वा वाक्यानि वदामः। पुस्तकं न पश्यामः पुस्तकं विना वदामः अस्तु वा? कृष्णार्जुन एकं वाक्यं यत्र तत्र। अहं गृहकार्यं कृतवती महोदय। तत्र कांश्चन प्रश्नाः सन्ति तदेव भगिनी अनन्तरं तदेव पश्यामि। यत्र जलम् अस्ति तत्र मीनाः भवन्ति। मीनाः भवन्ति तत्र प्रायः मीनाः भवन्ति। अस्तु राधा भगिनी। यत्र तत्र यत्र संस्कृतभारती कार्यक्रमम् अस्ति तत्र कार्यकर्ताः सन्ति। कार्यकर्तारः प्रथमं तु कार्यक्रमम् इति नास्ति कार्यक्रमः भवति। तत्र कार्यकर्तारः इति तत्र यथा
माता अथवा पिता पितरौ पितरः कार्यकर्ता कार्यकर्तारौ कार्यकर्तारः ऋकारान्तः पुल्लिङ्गः शब्दः। अस्तु तर्जनी भगिनी यत्र तत्र यत्र पुष्पाणि सन्ति तत्र भ्रमरः अस्ति। भ्रमरः अस्ति भ्रमरः अस्तु मल्लिकार्जुन यत्र वृक्षाः सन्ति तत्र वायुः सम्यक् अस्ति भवति। अस्तु कृष्णार्जुन यत्र तत्र पुनः एकं वाक्यं यत्र किं वदामि यत्र वृक्षाः वृक्षाः सन्ति तत्र अधिकं पर्णानि पतन्ति। पुनः वदतु यत्र वृक्षाः भवन्ति तत्र पर्णानि पतन्ति एव। अस्तु अधिकानि भवन्ति। अस्तु राधा भगिनी यत्र तत्र यत्र खाद्यानि सन्ति तत्र मम आर्यपुत्रः भवति। अस्तु तर्जनी भगिनी यत्र नार्यः पूजयन्ति तत्र देवाः रमन्ति। पूजयन्ति इत्युक्ते ताः पूजयन्ति इति। अत्र तु सूक्तिः किमस्ति यत्र नार्यस्तु पूज्यन्ते इत्युक्ते तासां पूजा भवति इति अर्थः। इत्युक्ते तत्र आदरभावः महिलासु आदरभावः अस्ति इति अर्थः। यत्र नार्यः पूज्यन्ते तत्र देवाः रमन्ति रमन्ते इति रमन्ते। तत्र रमन्ति इति न भवति, तत्र तु रूपं भिन्नं रमन्ते इति भवति। मल्लिकार्जुन यत्र उत्सवं भवति तत्र मन्दिरेण बहवः जनाः भवन्ति। इदानीं भवान् यत् वाक्यम् उक्तवान् तद् वाक्यं पुनः वदतु। एकक्षणम् भवान् यत् उक्तवान् तदेव वदतु, अन्यत् तत्र किमपि परिवर्तनं मा करोतु। कृष्णार्जुन तर्जनी राधा भगिनी भवन्तः त्रयः अपि मल्लिकार्जुन महोदयः यत् वाक्यं वदति तद् वाक्यं लिखन्तु भवन्तः। अस्तु वा? शार्ट् हैंड अपि चिन्ता नास्ति, शीघ्रं लिखन्तु। मल्लिकार्जुन वदतु। यत्र उत्सवं भवति वदतु। तत्र मन्दिरेण बहवः जनाः सन्ति। लिखितवन्तः वा? यत्र उत्सवं भवति तत्र मन्दिरेण बहवः जनाः सन्ति इति महोदयस्य वाक्यं। तत्र वाक्यं लिखितवन्तः वा? भवानपि लिखतु मल्लिकार्जुन। लिखित्वा इदानीं तत्र किञ्चित् तत्र परिशीलनं कुर्मः। तत्र दोषः अस्ति वा न वा न जानामि। दोषः अस्ति तर्हि परिष्करणं कुर्मः, दोषः नास्ति चिन्ता नास्ति। अस्तु वा? भवतां कृते इतः 60 सेकेण्ड्स् ददामि। अस्तु वा? पुनः वाक्य कः प्रश्नः भगिनी? अत्र एकं दोषम् अस्ति। अधुना दोषः नास्ति, परन्तु भवती लिखितवती वा? आं लिखितवती। पुनः परिशील्य परिष्कृत्य लिखतु। पुनः शुद्धं वाक्यं लिखतु। 60 सेकेण्ड्स्। अस्तु सम्यक्। तर्हि तत्र मल्लिकार्जुनमहोदयस्य मूलं वाक्यं यत् सः उक्तवान्
अस्माकं तत्र दोषः सन्ति चेदेव दोषः न सन्ति चिन्ता मास्तु। कः वदति परिशीलनं कृतं परिष्करणमपि कृतं केनचित् कृतः? राधा भगिनी वदतु। भवान् ओके यत्र उत्सवं भवति तत्र मन्दिरे बहवः जनाः भवन्ति। मन्दिरेण इति नास्ति, मन्दिरे इति। मन्दिरेण इति तृतीया विभक्तिः। साधनं भवति तत्र मन्दिरे इति, तत्र स्थानं सूचयति। मन्दिरे इति, मन्दिरेण इति नास्ति। अस्तु वा मल्लिकार्जुनमहोदय? सम्यक्। अस्तु कृष्णार्जुनमहोदय, अन्यत् किमपि अस्ति वा? न महोदय, यत्र अहं मन्दिरं I brought mandiram forward. यत्र मन्दिरे उत्सवं भवति तत्र बहवः जनाः भवन्ति। सत्यमेव। अस्तु, यत्र मन्दिरम् उत्सवं यत्र उत्सवं भवति तत्र मन्दिरे। अस्तु, अनन्तरं तर्जनी भगिनी। यत्र उत्सवः अस्ति तत्र मन्दिरे बहवः जनाः सन्ति। तत्र सम्यक्। तत्र प्रथमं तु उत्सवम् इति नास्ति, उत्सवः यथा कार्यक्रमः अस्माकं सर्वेषां कृते। अस्माकं एव अहं वदामि। भवती उक्तवती, परन्तु राधा भगिनी मल्लिकार्जुन। क्षम्यताम्। न भवती सम्यक् एव। एकक्षणम् अहं वदामि। उत्सवः इति तत्र रूपं शुद्धं, तत्र उत्सवम् इति नास्ति। तत्र तमिळ् तेलुगु इत्यादि भाषासु तत्र प्रभावः अस्ति किल, तदर्थमेव कार्यक्रमम् उत्सवम् इति वदामः। तत्र दोषः। उत्सवः इति रामः, कार्यक्रमः रामः इव, अकारान्त पुल्लिङ्गशब्दः। अस्तु वा? द्वितीय कथं जानीमः महोदय? अभ्यासः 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 अभ्यास एव कौन्तेय, अन्यत् किमपि नास्ति। अस्तु, तर्हि तत्र द्वितीयं तत्र यथा राधा भगिनी उक्तवती मन्दिरेण इति नास्ति, मन्दिरे। परन्तु अत्र किम् अस्ति, मन्दिरे इति वदामः, मन्दिरम् इति तत्र स्थानं सूचयति। यत्र तत्रापि मन्दिरं स्थानं सूचयति, तर्हि गो तत्र मन्दिरे इति न भवति। उदाहरणं किमर्थं तत्र आङ्ग्लभाषया तत्र किं वदामः, where there is a program, there temple, in the temple lot of people will be there. Doesn't make sense. So when there is a program in the temple, यदा उत्सवं भवति, यदा उत्सवः भवति तदर्थमेव यत्र तत्र इति भिन्नं, यदा तदा इति भिन्नं। तदर्थमेव अत्र किं करणीयमस्ति, यत्र उत्सवः भवति तत्र अधिकाः जनाः भवन्ति, तावदेव। तत्र इतोपि एक कीप वन थिंग इन माइंड, यत्र तत्र इत्युक्ते किं, स्थानं सूचयति। स्थानं यदा स्थानं सूचयति, यू डोंट हैव टू इंट्रोड्यूस अनदर स्थानं तत्र कुर्वन्ति चेत् दोषः तत्र। यथा आङ्ग्लभाषा भवति अत्रापि यदा तदा इति समयः, तदा भवन्तः समयं मा योजयन्तु, सायङ्कालः इत्यादिकं। उदाहरणं यदा पिता आगच्छति तदा सायङ्कालः भवति, प्रायः सम्यक् अस्ति। परन्तु तत्र आवश्यके तावत् यदा तदा इति अस्ति, तत्र पुनः नूतनं समयसूचकं पदं मा योजयन्तु। यत्र तत्र इति स्थानं, तत्र स्थानसूचकं पदं पुनः मा योजयन्तु। अस्तु वा? यत्र उत्सवः अस्ति तत्र अधिकाः जनाः भवन्ति। अहं पुनः पुनः किं वदामि, सर्वदा भवन्तः
यदा वाक्यानि वक्तुम् इच्छन्ति काम्प्लिकेटेड् वाक्यानि एव वक्तुम् इच्छन्ति सरलानि वाक्यानि वदन्तु चिन्ता नास्ति तद् पदत्रयं पदचतुष्टयं सत्यं कुत्रचित् अथवा कदाचित् पदत्रयम् इत्युक्ते पदत्रयं इतोपि अधिकानि पदानि आवश्यकानि भवन्ति एव तत्र उदाहरणं यत्र तत्र इति अस्ति तत्र पदद्वयम् अस्ति एव तत्र सो पदत्रयेण वाक्यं संपूर्णं न भवति. My intention was where there is a temple, the lot of Indian crowd, but aham तद् भिन्नं उत्सवम् अधिकं हा सो तदर्थमेव तत्र किं करणीयमस्ति तदेव भवान् मन्दिरम् उत्सवः सर्वं तत्र एकः एव विषयः भवति तेन सुलभं भवति यत्र उत्सवः तत्र अधिकाः जनाः तदपि तत्र एतादृशेषु अपि यत्र तत्र इत्यादिषु शक्य यदि आवश्यकं तदा एव क्रियापदं योजयन्तु क्रियापदं नावश्यकं चिन्ता मास्तु आरम्भे किमर्थमित्युक्ते प्रथमं तु तत्र कथं वाक्यं रचयामः इति अत्र आगच्छतु अनन्तरमेव अन्यानि पदानि योजयन्तु उदाहरणं यत्र उत्सवः तत्र जनाः पर्याप्तं यत्र उत्सवः तत्र जनाः अनन्तरं वा तत्र क्रियापदं योजयन्तु यत्र उत्सवः भवति तत्र जनाः भवन्ति इति किमर्थम् उत्सवः इति एकवचने अस्ति जनाः इति बहुवचने भवति तत्र कश्चित् क्लेशः वर्तते कदाचित् अस्माकं तद् कम्प्यूटर् अत्र तथा कार्यं न करोति शीघ्रं कदाचित् एकवचनस्थाने बहुवचनस्थाने एकवचनं योजयामः तदर्थमेव यावश्शक्यते तावत् सरलं चिन्तयामः अस्तु वा तर्हि इतोपि किञ्चित् समयः अस्ति मम पुत्र एकं वाक्यं वक्तुम् इच्छति वा अस्तु वदतु नाम किं प्रथमं तु नाम इति वदतु अर्जुन न भवतीं पृष्टवान् वा नाम वदतु इति सः वदतु नाम किं मम नाम अर्जुन सम्यक् अर्जुन वदतु वाक्यं किं यत्र गृहमस्ति तत्र प्रकोष्ठाः सन्ति अस्तु इदानीम् एवं करोतु भवान् नूतनम् एकं वदतु अन्यत्र अत्र पश्यतु अन्यत्र कुत्रापि मा पश्यतु मां पश्यतु स्क्रीन् पश्यतु एकं वाक्यं वदतु पुनः नूतनं यत्र तत्र अहं हिंट ददामि वा हिंट वर्ड अर्जुनः कोलाहलः फटाफट अर्जुनः कोलाहलं करोति नो यत्र तत्र योजयतु यत्र अर्जुनः यत्र अर्जुनः अस्ति तत्र कोलाहलः भवति सम्यक् उत्तमं तर्जनी भगिनी हाई ददातु सम्यक् उत्तमं धन्यवादः स्वागतं सम्यक् उत्तमं सो तत्र अद्य संस्कृतवर्गः भवति किन्तु सपादषड्वादने भवति इति अहम् उक्तवान् अहं किम् उक्तवान् अद्य संस्कृतवर्गः निश्चयेन भवति किन्तु सपादषड्वादने भवति इति उक्तवान् अनन्तरं तदा काचित् महिला सूचितवती अहं प्रायशः आगच्छामि अहं न जानामि समयः भवति अहं प्रायशः आगच्छामि अनन्तरं तत्र अन्य एकः पृष्टवान् भवान् आगच्छति किल अहम् उक्तवान् आम् अहम् आगच्छामि इति किन्तु निश्चयेन प्रायशः किल इति 4 पदानि किन्तु इत्युक्ते यथा हिंदी भाषया परन्तु इत्यादिकं भवति किल तथैव
संस्कृतभाषया परन्तु अपि अस्ति पदं किन्तु परन्तु किन्तु उदाहरणं अहं पृच्छामि गृहपाठं कृतवन्तः वा तत्र उत्तरम् आगच्छति आं गृहपाठं कृतवान् किन्तु किन्तु किं किन्तु संपूर्णं न कृतवान् संपूर्णतया न कृतवती इति उत्तरम् आगच्छति किन्तु इति निश्चयेन श्वः मम पुत्रः आगमिष्यति श्वः मम पुत्रः आगमिष्यति यदा मम पुत्रः आगमिष्यति गृहम् आगच्छति अन्तः आगच्छति गृहस्य अन्तः मम शुनकी कुल्फी इति अस्ति सा निश्चयेन तत्र तं लालायते एवं करोति तत्र लालायते निश्चयेन लालायते कुल्फी मरुतं निश्चयेन लालायते लालायते तत्र निश्चयेन इति नवंबर मासे निर्वाचनं निश्चयेन भविष्यति तत्र प्रायशः इत्यादिकं नास्ति वृष्टिः भवतु हिमपातः भवतु किमपि भवतु अमेरिका देशे नवंबर मासे निर्वाचनं भवति एव निश्चयेन इति प्रायशः अग्रिमसप्ताहे अस्माकं वर्गः प्रायशः समये भवति समयः इत्युक्ते 6:00 इति अस्ति किल आरम्भसमयः 6:00 एव आरम्भः भवति अहं न जानामि कदाचित् विलम्बेन भवेत् कदाचित् पूर्वं भवेत् प्रायशः कृष्णार्जुन महोदय भवान् न्यूजर्सी राज्ये वसति किल आं महोदय किल इति प्रश्नः तत् अस्तु वा इदानीम् एकैकं वाक्यं वदामः भवतः प्रश्नः अस्ति वा कृष्णार्जुन न महोदय अस्तु एकैकं वाक्यं वदामः प्रथमं तु किन्तु इति तत्र पुस्तकं न पश्यामः पुस्तकम् अदृष्ट्वा वदामः वाक्यानि किन्तु इति भवतां हिंदी भाषा अस्ति किल फिर वा किं तद् न जानामि किं वदन्ति भवन्तः बट तद् आङ्ग्लभाषया हिंदी भाषया लेकिन लेखिन् लेखिन् तदेव तदेव एकैकवाक्यं शीघ्रं शीघ्रम् अहं वदामि महोदय अस्तु वदतु वदतु अहं गृहकार्यं कृतवती किन्तु इदानीं न उपलब्धम् इदानीं कुत्रापि स्थापितवती अस्तु कृष्णार्जुन अहं अथवा अहं वदामि अहं गृहपाठं कृतवान् परन्तु मम शुनकी खादितवती कृष्णार्जुन अहं कार्यालयं गतवान् किन्तु तत्र कोऽपि न सन्ति न आसीत् कोऽपि कोऽपि इत्युक्ते एकवचने कोऽपि न आसीत् अस्तु तर्जनी अहम् उद्याने किन्तु ओके अहं चलितुमिच्छामि किन्तु समयः नास्ति मल्लिकार्जुन अहं संस्कृतपुस्तकं पठामि किन्तु किन्तु न स्मरामि किन्तु यत् पठामि तत् न स्मरामि अस्तु यत् पठामि तत् न स्मरामि अस्तु राधा भगिनी तथैव निश्चयेन इति निश्चयेन उदाहरणं श्वः अहं निश्चयेन मम शुनकीं कुल्फीं
चलनार्थं नयामि, निश्चयेन नयामि। अहं आगस्ट् मासे निश्चयेन भारतं गच्छामि। अस्तु, कृष्णार्जुन। डिसेम्बर् मासे निश्चयेन नो शैत्यं शीतलं शैत्यं भवति। शैत्यं भवति। तर्जनी निश्चयेन। निश्चयेन योजयामि वा या किन्तु? न भगिनी, किन्तु अभवत्, निश्चयेन इदानीं। अहं निश्चयेन गृहकार्यं करिष्यामि। करोमि, करोमि। किन्तु किन्तु समयः नास्ति। न, कर्तुमिच्छामि, निश्चयेन कर्तुमिच्छामि, परन्तु किन्तु समयः नास्ति। मल्लिकार्जुन, निश्चयेन। वसन्तमासेन निश्चयेन बहवः पुष्पाणि सन्ति। महोदय, भवान् पुनः कवलं तृतीया वाक्यं। विभक्ति योजितवान्। मासे, वसन्तमासे मासे पुष्पाणि भवन्ति, अधिकानि पुष्पाणि भवन्ति। अस्तु, प्रायशः इति। सो प्रायशः अहम् अद्य बहिर्गच्छामि। प्रायशः, न जानामि गच्छामि वा न वा इति। प्रायशः गच्छामि। अथवा अद्य वृष्टिः भवति वा? एकक्षणं। प्रायशः भवति। मेघाः सन्ति अत्र प्रायशः भवन्ति। सो प्रायः, प्रायेण, प्रायशः समान अर्थः। प्रायः, प्रायेण, प्रायशः इति समानानि पदानि, समानार्थकानि पदानि। राधा भगिनी, प्रायशः। प्रायशः अद्य अहं 10 निद्रां करोमि। कृष्णार्जुन। अग्रे सप्ताहे अहं प्रायशः संस्कृत गृहपाठं करोमि। अग्रिमे सप्ताहे प्रायशः गृहपाठं करोमि। अस्तु, प्रायशः इत्यपि उक्तवान्, सम्यक्। तर्जनी महोदय, अग्रिम कुत्र करणीयम्? अग्रिमे इत्युक्ते अस्मिन् सप्ताहे न, अग्रिमे सप्ताहे। न, अग्रिम उपयुज्य अपि वाक्यं वदनीयं वा? अग्रिम कुत्र? अग्रिम नास्ति, प्रायशः इति। प्रायशः इति इदानीं न महोदय, अग्रिमे सप्ताहे भवान् उक्तवान् खलु। अग्रिम अपि सम्यक् पदं वा? कुत्रापि तत् पदम् आगच्छति वा? अग्रिम न, इदानीं तु प्रायशः इति पदं तत्र कृष्णार्जुनमहोदयः तथा उक्तवान्। अग्रिमे सप्ताहे इति तस्य वाक्यमासीत्। That I understood, Mahadaya. What I am asking is, agrima is a correct word to use anywhere? सम्यक् एव, अग्रिमे सप्ताहे सम्यक् एव अस्ति। अग्रिम इति नास्ति तत्र। अग्रिमः विशेषणं किल। अग्रिमः, अग्रिमा, अग्रिमम् इति भवति। तदर्थे सः अग्रिमे सप्ताहे, सः तु अग्रे इति उक्तवान्, तदर्थम् अहम् उक्तवान् अग्रे इति मास्तु, अग्रिम सप्ताहे इति एकं पदं तथा वदतु इति। So that मूलपदं root word that अग्रिमे अग्रिम इति। यथा उत्तम इति विशेषणमस्ति। अकारान्त पुल्लिङ्गः उत्तमशब्दः,
उत्तमः उत्तमाः इति भवति किल उत्तमः बालकः तथा अग्रिमः इति भवति अग्रिमः अग्रिमौ अग्रिमाः इति अकारान्त पुल्लिङ्गशब्दः तथैव आकारान्त स्त्रीलिङ्गशब्दः अग्रिमा इति भवति ओहो अनन्तरम् अकारान्त नपुंसकलिङ्गशब्दः अग्रिमा इति भवति परन्तु रूपाणि तु अग्रिमम् अग्रिमे अग्रिमानि तथा भवन्ति अस्तु अग्रिमाणि प्रायः धन्यवादः तत्र तर्जनी प्रायशः श्वः अहं कार्यालये गच्छामि कार्यालयं गच्छामि कार्यालये कार्यमस्ति कार्यालयं गच्छामि मल्लिकार्जुन यदा यात्रा भवति तदा अहं विमानाश्रयं प्रायशः गमिष्यामि अस्तु यदा अस्तु so it's प्रायशः before or early Probably. न तत्र प्रायशः इति किमस्ति किमपि कार्यं तत्र यदा यात्रा भवति तदा तु निश्चयेन गच्छति किल प्रायशः किम् oh प्रायशः probably okay I thought it's before or early प्रायशः no okay I got it wrong okay sorry maybe also right so Maybe. महोदय किं भवान् मल्टिटास्किंग करोति वा अत्र अस्ति वा कुत्र अस्ति न प्रायशः अहं early अन्यथा चिन्तितवान् प्रायशः अन्यः अर्थः इति चिन्तितवान् सम्यक् निश्चयेन सः अर्थः नास्ति प्रायशः इति प्रायशः इत्येव अर्थः भवति सम्यक् वाक्यं मल्लिकार्जुन महोदय प्रायशः अस्तु चिन्तयतु चिन्त्य सो राधा भगिनी किल इति किल उदाहरणं किल इति तत्र प्रश्नार्थके भवति प्रश्नरूपेण भवति उदाहरणं राधा भगिनी श्राव्या डेन्वर् वसति किल आं महोदय तथा किल राधा भगिनी एकं वाक्यम् अथवा एकः प्रश्नः तर्जनी भगिनी भवती कैलिफोर्निया नगरे वसति किल न अहं न्यू जर्सी राज्ये वसामि निश्चयेन कृष्णार्जुन अमेरिका देशस्य what do you call president राष्ट्रपति अध्यक्ष बाइडन महोदय किल आम बाइडन महोदय सत्यं तर्जनी भगिनी प्रश्नः किल कृष्णार्जुन महोदय त्वम् आर्षविद्या गुरुकुले संस्कृत भारत्याः शिबिरे आगच्छसि किल न महोदय अहं न गतवान् किमर्थं गच्छतु there is a shibir this weekend शिबिरं संस्कृत शिबिरं महोदय you can learn lot of संस्कृतं there कृष्णार्जुन जी आर्षविद्या गुरुकुले वयं सर्वे गुरुकुले अहं पूर्वं गतवान् एकवारं न तद् भिन्नं शिबिरं गतवान् वा संस्कृत शिबिरं न गतवान् महोदय एतत् संस्कृत शिबिरम् आर्षविद्या गुरुकुलं केवलं स्थानं तावदेव तत्र परन्तु संस्कृत शिबिरं मुख्यं गच्छतु भवान् तत्र सम्यक् रीत्या पठितुं शक्नोति अभ्यासः भवति अनन्तरम् अन्यैः सह मेलितुं शक्नोति
तर्जनी भगिनी भवती गच्छति वा? प्रयत्नं। वयं सर्वे गच्छामः। सम्यक्। कृष्णार्जुन जी गच्छतु, सम्यक् भवति। Is it मे okay मासे if I अस्ति। leave the class? It's 10:25 here. अस्तु अस्तु, गच्छतु गच्छतु, भवती गच्छतु। Um, मल्लिकार्जुन शुभरात्रि। शुभरात्रि महोदय। धन्यवाद। किल इति शीघ्रं। रामानुजः विशिष्टाद्वैतं स्थापितवती किल? स्थापितवान् किल? स्थापितवान् किल? आम् आम्, अस्तु, सम्यक्। तर्हि एतत् सर्वम् अस्मिन् सप्ताहे अभ्यासं कुर्वन्तु। अग्रिमसप्ताहे अवशिष्टान् अंशान् वयं पठामः। इतोपि अंशद्वयम् अस्माभिः पठनीयम् आसीत्, परन्तु किञ्चित् विलम्बेन अस्माकं वर्गस्य आरम्भः जातः, तदर्थं पठितुं न शक्तवन्तः। चेत् नो चेत् इति। सो चेत् इति तत्र उदाहरणं, गृहपाठं करोति चेत् संस्कृतं सम्यक् अवगच्छति। गृहपाठं नो चेत् न अवगच्छति। चेत् नो चेत् इति तत्र भवन्तः तत्र एकं हिंदी चलच्चित्रम् आसीत्, श्रीमान् और श्रीमती इति। भवन्तः दृष्टवन्तः वा? प्रायः तत्र संजीव कुमार आसीत्। न स्मरामि महोदय। तत्र दृष्टवान्। पुरातनं चित्रं प्रायः। सो तत्र एतस्य विवाहः भवति, कस्य? तत्र चित्रे नायकस्य। सो नायिका आगच्छति, एषः तत्र सर्वदा ताम् एवं वदति, तत्र प्रभाते उत्तिष्ठति, उष्णजलं तत्र जलम् उष्णीकृतवती किल? नो चेत् इति वदति। सा तु भयभीता भवति, उष्णीकरोति। तदनन्तरं यदा स्नानानन्तरम् आगच्छामि तदा प्रातराशः सिद्धः भवेत्, नो चेत् इति वदति। वाक्यं सम्पूर्णं न करोति सः। एषा एवमेव तत्र आदिनं सः वदन् भवति, एषा तु भीत्या सर्वं करोति, पत्नी नूतना अपि। किञ्चित् कालः जातः, एतस्याः तत्र मातुलानी वा काचित् द्रष्टुम् आगच्छति। सामान्यतः वयं यदा विवाहानन्तरं पुत्री यत्र गतवती तस्याः पत्युगृहं वयं गच्छामः किल, तत्र कथं प्रवर्तते इत्यादिकं ज्ञातुम्। अनन्तरम् एषा किञ्चित् ज्येष्ठा अस्ति, सर्वं पश्यति। अनन्तरं तत्र पृच्छति, कथम् अस्ति? सर्वं सम्यक् अस्ति, परन्तु एवं सर्वं सिद्धं करणीयमस्ति मया। तत्र सिद्धं न करोति चेत् किं भवति न जानामि, परन्तु सः तु एवं वदति, एवं करोतु, नो चेत् किम् इति पृच्छतु श्वः, अनन्तरं पश्यामः इति शेषा वदति। अनन्तरदिने सः तत्र तद्दिने एव सायङ्काले सः आगच्छति। आगत्य अहम् आगतवान्, काफी सिद्धं वा इति। नो चेत् एषा पृच्छति, नो चेत् किम् इति। नो चेत् अहं न पिबामि इति वदति सः। तत्र सम्यक् अस्ति, तत्र वर्ण तत्र भवतां हिंदी भाषया वर्ण इति किमपि वदन्ति किल भवन्तः, तत्र वर्ण किमपि तथा अस्ति किल। सः तु कदापि तत्र सम्पूर्णं न करोति वाक्यस्य, केवलं तावदेव वदति। तदेव चेत् नो चेत् वा। तर्हि मङ्गलश्लोकम् उक्त्वा समापयामः। कृपया तदपि पठन्तु। क्षिपति क्षिपितवान् सम्यक् वा? क्षिप्तवान् क्षिप्तवन्तः, क्षिपति क्षिप्तवान् क्षिप्तवन्तः इति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।
ओम शांति शांति शांति। शुभरात्रि। पुनः शुभरात्रि। मिलामः। शुभरात्रि। धन्यवादः महोदय। नमस्ते। धन्यवादः। शुभरात्रि।